श्री तुलसीदेवी अष्टोत्तरशतनामावली ॐ श्री देव्यै नमः ॐ श्री सुक्यै भद्रायै नमः ॐ श्रीमनोज्ञपल्लवयै नमः ॐ पूज्यायै नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ ज्ञानविज्ञानजनन्यै नमः ॐ तत्त्वज्ञानप्रियायै नमः ॐ जानकी जानकीदुःखसमन्यै नमः ॐ <ओम> जनार्दनप्रियायै नमः ॐ सर्वकल्मषसंहत्यै नमः ॐ स्मरकोटिसमप्रभायै नमः ॐ पाञ्चालीपूज्यचरणायै नमः ॐ पापारण्यदवानलायै नमः ॐ कामितार्थप्रदायै नमः ॐ गौरी शारदा गौरीशारदासंसेवितायै नमः ॐ वन्दारुजन मन्दारायै नमः ॐ निलम्पाभरणसप्तयै नमः ॐ लक्ष्मीचन्द्रसहोदर्त्यै नमः ॐ सनकादिमुनिध्येयाय नमः ॐ कृष्णानन्दजनित्र्यै नमः ॐ चिदानन्दस्वरूपिण्यै नमः ॐ नारायण्यै नमः सत्यरूपायै नमः ॐ मायातीतायै नमः ॐ महेश्वत्यै नमः ॐ वदनच्च विनिर्भूतराका नमः ॐ पूर्णनिशाकरायै नमः ॐ नमः ॐ सन्निटलभासुरायै नमः ॐ शुभप्रदायै नमः ॐ शुद्धायै पल्लवोष्ट्यै नमः ಓಂ ಪದ್ಮಖ್ಯೈ ನಮಃ ಓಂ ಪುಲ್ಲ ಪದ್ಮಲೈಕ್ಷಣ ನಮಃ ಓಂ ಚಾಂಪೇಯಕಿಕಾರ ನಮಃ ಓಂ ದಂಡ ಓಂ ಮಂದಸ್ಮಿತಾಯೈ ನಮಃ ಓಂ ಮಂಜುಳಾಗ್ಯೈ ನಮಃ ಓಂ ಮಾಧವ ಪ್ರಿಯ ಭೈ ನಮಃ ಓಂ ಮಾಣಿಕ್ಯಕಂಕಲಧರೈ ನಮಃ ಓಂ ಮಣಿಕುಂಡಲಮಂಡಿ ನಮಃ ॐ इन्द्रसम्पत्कर्त्यै नमः ॐ शक्त्यै नमः ॐ इन्द्रगोपनीभांशुकाय नमः ॐ क्षीराब्दितनयायै नमः ॐ क्षीरसागरसंक्षीवायै नमः ॐ शान्तिकान्तिगुणोपेताय नमः ॐ बृन्दानुगुणसम्पत्यै नमः ॐ पूतात्मिकायै नमः ॐ पूतनादिस्वरूपिण्यै नमः ॐ योगध्येयायै नमः ॐ योगानन्दपदाय नमः ॐ चतुर्वर्गप्रदाय नमः ॐ चातुर्वर्णैकपावनायै नमः ॐ त्रिलोकजनन्यै नमः ॐ ग्रहमेधिसमाराध्याय नमः ॐ सदानाङ्गनपावनाय नमः ॐ मुनीन्द्रहृदयावासायै नमः ॐ मूलप्रकृतिसंहिकायै नमः ॐ ब्रह्मरूपिण्यै नमः ॐ परञ्ज्योतिषै नमः ॐ अवाजनसगोचराय नमः ॐ पञ्चभूतात्मिकायै नमः ॐ पञ्चकलात्मिकाय नमः ॐ योगायै नमः ॐ अच्युतायै नमः ॐ यज्ञरूपिण्यै नमः ॐ संसारदुःखसमन्यै नमः ॐ सृष्टिस्थित्यन्तकारिण्यै नमः ॐ सर्वप्रपञ्चनिर्मात्यै नमः ॐ वैष्णव्यै नमः ॐ मधुरस्वरूपायै नमः ॐ नितरीश्वराय नमः ॐ निर्गुणाय नित्याय नमः ॐ निराटङ्कायै नमः ॐ दीनजनपालनातत्पराय नमः ॐणत्किङ्किणीकाजालरत्न कीन नमः ॐ काञ्चीलसत्कटाय नमः ॐ चलन्मञ्जीरचरणाय नमः ॐ चातुराससेविताय नमः ॐ अहोरात्रिकारिण्यै नमः ॐ मुक्ताहारभराक्रान्ताय नमः ॐ मुद्रिकारत्नबासुराय नमः ॐ सिद्धिप्रदायै नमः ॐ अमलायै कमलायै नमः ॐ लोकसुन्दर्यै नमः ॐ हेमकुम्भकुचद्वयाय नमः ॐ लसितकुम्भचद्वयायै नमः ॐ चञ्चलायै लक्ष्म्यै नमः ॐ श्रीकृष्णप्रियायै नमः ॐ रामप्रियायै नमः ॐ विष्णुप्रियायै नमः ॐ शाङ्कत्यै नमः ॐ शिवशङ्कत्यै नमः ॐ तुलस्यै नमः ॐ कुन्दकुट्मलरदनाय नमः ಓಂ ಪಕ್ವಬಿಂಬೋಶ್ಚ್ಯೈ ನಮಃ ಓಂ ಶರಚಂದ್ರಿಕಾಯೈ ನಮಃ ಓಂ ಚಾಂಪೇಯ ನಮಃ ಓಂ ಕಂಬುಸುಂದರಗ ನಮಃ ಓಂ ತಟಿಲ್ಲತಾಂಗ್ಯೈ ನಮಃ ಓಂ ಮತ್ತಬಂಧುರಕುಂತಲಯ ನಮಃ ಓಂ ನಕ್ಷತ್ರಾಯ ನಮಃ ರಂಭಾನಿ ಬೋರ್ ಯುಗ್ಮಾಯೈ ನಮಃ ಓಂ ಸೈಕತಸ್ರೋಣ್ಯೈ ನಮಃ ॐ मदकन्धीरवमध्यायै नमः ॐ कीरवाण्यै नमः ॐ श्रीमहा नमः इति श्री तुलसीदेवी सम्पूर्णम्